पवित्र वाजस्य न प्रासवे मातरं महेमदेतिर्नामवचसा करामहे यस्यामिदं विश्वं भुवनमाविवेश तस्यान्नो देवस्य पिता धर्मसाविषक् विश्वे अद्य भूते विश्वे भवन्त्वग्नयः समिद्धः विश्वे न देवा अवसागमन्तो विश्वमस्तद्रवेणं वाजो अस्मे वाजो न सप्त प्रदेशश्चतस्रोमापरापदाः वाजो न विश्वेर्देवेर्धनसादायिकावतो वाजो न अद्य प्रसोवादिदानं वाजो देवा रतुभिः वाजो हिमा सर्वा वेदञ्चकार सर्वा आशा वाजपदद्भवेयं वाजः पुरस्तादुतमध्यतो नो वाजो देवान् हविषाः वर्धयाते वाजो हिमा सर्वा वेदञ्चकार विश्वा आशा वाजपदर्जयेयम् सम्मासृजामि पयसा पृथिव्या सम्मासृजाम्यद्भिरोषदिभिः सोऽहं वाजग्सनेयमग्ने पयः पृथिव्यां पयवोषधिषु पयो दिव्यन्तरिक्षे पयो भाः पयस्वते प्रदिशस्वन्तु मह्यम् देवस्य त्वासविदुः प्रसावेश्विनोः बाहुभ्यां रोष्णाहस्ताभ्यां सरस्वत्यै वाचो यन्तर्यन्त्रेणाग्ने साम्राज्येन विषञ्च मे ऋतधामाग्निर्गन्धर्वः तस्यौषधयोऽप्सरसो मुदो नाम सना इदं ब्रह्मक्षत्रं पादु तस्मै स्वाहा वार्ताभ्यः स्वाहा मग्नस्तनमोर्जस्वन्तं धयापां प्रपेणमग्ने शरीरस्य मध्ये उत्सञ्जुषस्व शतधारमर्वन् समुद्रियज्ञ सदा नमावेशस्वा घृतं मे मिक्ष घृतमस्य योनिर्घृत श्रुतो घृतं वस्य धामा अनश्वथमावाहमादयस्व स्वाहा घृतं ऋषभवक्षे हव्यम् समुद्रादो नर्मदो मां उदारदुपाज्ञ सुनासमामृतमानट घृतस्य नाम गुह्यं यदस्ते जिह्वा देवानामृतस्य नाभे
वयन्नाम प्रब्रवामाघृतस्यास्मिन् यज्ञे धारयामानमोभिः उपब्रह्माशनवच्छस्यमानञ्जतशृङ्गो त्वमेद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वेषेर्ष सप्तहस्ताः सो अस्याम् वृथा बद्धो वृषभोरवेति महोदेवो मर्त्याम् आविवेशाम् वृथा हितं पणिभिर्गुह्यमानङ्गवे देवासो धृतमण्डविन्दन् इन्द्रयज्ञसूर्ययज्ञजानवेनादेकज्ञ स्वधया निष्ठा दक्षोः एतार्षन्ति हृद्यात्समुद्राच्छतव्रजात् विपुनानावचक्षे घृतस्य धारा अभिजागशेनेरण्ययो वेतसो मध्यासाम् सम्यक् श्रावन्ते सरितो नभेना अन्तर्हृदा मनसा पूयमानाः घृतस्य धारा अर्षाणवाजे काष्ठाभिन्दन्योर्मभिः पिन्वमानः अभिप्रावन्दसमाने वयोषा कल्याण्यस्मय मानसो अग्निम् घृतस्य धारा समिधो न सन्दता जोषाणो आहयति जातवेदाः अन्या इव वहतु मे तव ओ अञ्जन्याना अभिचाकशे मे यत्र सोमसूयते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यार्षतसुष्टुत्यङ्गव्यामाजिमस्मासो भद्रा द्रवेणानि धत्ता इमै यज्ञन्न यत देवता नो घृतस्य धारा मधो मत्पवन्ते धामन्ते विश्वं भुवनमधे श्रुतमन्तः सामुद्रे हृद्यन्तरायोषे अपामने च समिधेय आभृतस्तमस्याम मधो मन्दन्त ऊर्म्यम् वाजश्च मे प्रसवश्च मे प्रयादिश्च मे प्रसेदिश्च मे दूतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे ज्योतिश्च मे स्वश्च मे यज्ञेन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सोच मे चित्तं च माधेदं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च मे यज्ञेन कल्पन्ताम् ओजश्च मे सहश्च म आत्मा च मे तनोश्च मे शर्मा च मे वर्मा च मे अङ्गानि च मे स्थेनि च मे परोज्ञषि च मे शरीराणि च म आयुश्च मे जरा च मे यज्ञेन कल्पन्ताम् ज्येष्ठ्यं च माधिपत्यं च मे मन्युश्च मे भामश्च मे अमश्च मे भश्च मे हेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे मखश्च मे सन्धिश्च मे ज्ञात्रं च मे शेरं च मे लयश्च मे सोश्च मे पशोश्च मे यज्ञेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीला च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे सुकृतं च मे यज्ञेन कल्पन्ताम्
वित्तं च मे वेद्यं च मे भूतं च मे भविष्यच्च मे सुगं च मे सुपथ्यं च मरुद्धं च मरुध्यश्च मे युक्तं च मे क्लुप्त्यश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् चिन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे शीलं च मे लयश्च मे शोश्च मे प्रशोश्च मे यज्ञेन कल्पन्ताम् शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवेणं च मे भद्रं च मे श्रेयश्च मे वशेयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् ऊर्च मे सोमृता च मे रसश्च मे घृतं च मे मधु च मे सिद्धश्च मे सपेदश्च मे विषश्च मे विष्टश्च मे जैत्रं च महोद्दिव्यं च मे यज्ञेन कल्पन्ताम् घृतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे श्रीपातश्च मे मित्रं च मे भायं च मे सुगं च मे शयनं च मे शोषाश्च मे सुदिनं च मे यज्ञेन कल्पन्ताम् रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे ऋभु च मे प्रभु च मे पूर्णं च मे पूर्णतारं च मे क्वयावं च मे क्षेतं च मे अन्नं च मे कृश्च मे यज्ञेन कल्पन्ताम् रेहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे यज्ञेन कल्पन्ताम् अश्माः च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखादाश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीशं च मे त्रपो च मे श्यामं च मे लोकं च मे यज्ञेन कल्पन्ताम् अग्न्यश्च मापश्च मे विवृतश्च मवोषधयश्च मे कृष्णपत्याश्च मे कृष्णपत्याश्च मे ग्राम्याश्च मे पशवारण्याश्च मे वित्तं च मे वित्तश्च मे भूतं च मे भूतिश्च मे यज्ञेन कल्पन्ताम् असो च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे यामश्च मे इत्या च मे गतिश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे दाता च मे इन्द्रश्च मे स्पष्टाः च मे इन्द्रश्च मे मारुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे यज्ञेन कल्पन्ताम् पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे यज्ञेन कल्पन्ताम् अग्नेशुश्च मे रश्मिश्च मे दाभ्यश्च मे देवतिश्च मे वाग्नेशुश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्त्री च मे यज्ञेन कल्पन्ताम् आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्वदीयाश्च मे नित्यवल्यश्च मे सारिद्रश्च मे सारस्वतश्च मे पात्मेवतश्च मे हार्योजनश्च मे यज्ञेन कल्पन्ताम् श्रुतश्च मे समसाश्च मे वायुव्यान् च मे द्रोणकलशश्च मे ग्रावाहाश्च मे दिशवाने च मे पूर्वभृश्च माधवनीयश्च मे वेदिश्च मे वर्षश्च मे स्वगाकारश्च मे बभृतश्च मे यज्ञेन कल्पन्ताम् अग्निश्च मे कर्मश्च मे कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे देदिश्च मे
हृदिश्च मे द्योश्च मेऽङ्गुलाय षट्पारयोदिशश्च मे यज्ञानाकल्पन्ताम् व्रतञ्च मरुतवश्च मे संवत्सरश्च मे तपश्च मे अहोरात्रे ओर्वठे वे बृहद्रथन्तरे च मे यज्ञानाकल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पंचदश च मे पंचदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविज्ञासदश्च म एकविज्ञासदश्च मे त्रयोविज्ञासदश्च मे त्रयोविज्ञासदश्च मे पंचविज्ञासदश्च मे पंचविज्ञासदश्च मे सप्तविज्ञासदश्च मे सप्तविज्ञासदश्च मे नवविज्ञासदश्च मे नवविज्ञासदश्च म एकत्रज्ञासश्च म एकत्रज्ञासश्च मे त्रयस्त्रज्ञासश्च मे यज्ञानाकल्पन्ताम् द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विज्ञासदश्च मे विज्ञासदश्च मे चतुर्विज्ञासदश्च मे चतुर्विज्ञासदश्च मे अष्टाविज्ञासदश्च मे अष्टाविज्ञासदश्च मे द्वात्रज्ञासश्च मे द्वात्रज्ञासश्च मे षट्त्रज्ञासश्च मे षट्त्रज्ञासश्च मे चत्वारिज्ञासश्च मे चत्वारिज्ञासश्च मे चतुश्चत्वारिज्ञासदश्च मे चतुश्चत्वारिज्ञासदश्च मे अष्टाचत्वारिज्ञासदश्च मे यज्ञानाकल्पन्ताम् त्रयश्च मे त्रये च मे दिद्यवाच्च मे दिद्यौके च मे पंचाविश्च मे पंचावे च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाच्च मे तुल्यौके च मे यज्ञानाकल्पन्ताम् अष्टवाच्च मे पष्ठौके च म उक्षा च मे वसा च मे वृषभश्च मे वेकश्च मे देवश्च मे यज्ञानाकल्पन्ताम् स्वाहा प्रसवाय स्वाहा विदाय स्वाहा कृतावे स्वाहा असवे स्वाहा हर्पदाय स्वाहा अन्नमुग्धाय स्वाहा मुग्धाय वैनग्शनाय स्वाहा विनग्शनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतय स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेरान्मित्राय यन्तास्यमानः ऊर्जत्वा वृष्टे त्वा प्रजानां त्वाधिपत्याय आयुर्ः यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां चक्षुर्ः यज्ञेन कल्पतां श्रोत्रैः यज्ञेन कल्पतां वाग्यज्ञानाकल्पतां मनोः यज्ञानाकल्पताम् आत्मा यज्ञानाकल्पतां शिक्षं यज्ञानाकल्पतां ब्रह्म यज्ञानाकल्पतां यज्ञो यज्ञानाकल्पतां ज्योतिर्ः यज्ञानाकल्पतां स्वर्ः यज्ञानाकल्पतां स्तोमश्च यजुश्च रक्तसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्नामृता अभोम प्रजापद प्रजा अभोम वे स्वाहा वाजस्य न प्रासद मातरं महे मदे जन्नाम वचसा करामहे यस्यामिदं विश्वं भुवनमा विवेशतस्यान्न देवः साविता धर्मा साविषक् विश्वे अद्य मरुतो विश्व ऊते विश्वे भवन्त्वग्नयः समिद्धोः विश्वे न देवा अवसागमन्तु विश्वमस्त्वद्रवेणं वाजो अस्मे वाजो न सप्तप्रदिशश्चतस्रो वा परावताः वाजोः नो विश्वेर्देवेर्धना साता इहावतु वाजो नो अद्य प्रसोवादिदानं वाजो देवा ऋतुभिः कल्पयते वाजो हिमा सर्वा वेरञ्चकार सर्वा आशा वाजापतिर्
भवेयम् आजः पुरस्तादुतमध्यतो नो वाजो देवान् अविषा वर्धयते वाजोऽसिमा सर्वा वेदञ्चकार विश्वाशा वाजापतिर्जयेयम् सम्मासृजामि पयासा पृथिव्या सम्मासृजा न्यद्भिरोषादिभिः सोऽहं वाजज्ञसनेयमग्ने पयः पृथिव्यां पयोषधेषपयो दिव्यन्तरिक्षे पयो अध्वाः पयस्वते प्रदेशः सन्तो मह्यम् देवस्य त्वा सवितुः प्रासादेष्टिनोर्बाहुभ्यां पोष्णहस्ताभ्यां सरस्वत्यै वाचो यन्त्रेणाग्ने साम्राज्येनाभिषिञ्चामि ऋतधामाग्निर्गन्धर्वः तस्यौषधयोऽप्सरसो मुदो नाम सना इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सद्यहितो विश्वसामासोर्यो गन्धर्वः तस्य मरीचयोऽप्सरसा आयुवो नाम सना इदं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सुषुम्नश्चन्द्रभागन्धर्वः तस्य नक्षत्राण्यप्सरसो भेकुरायो नाम सनायितं नक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा ऋषिरो विष्णव्यजावतो गन्धर्वः तस्यापो अप्सरसवोर्जो नाम सनायुधं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा भुजस्व वर्णो यज्ञो गन्धर्वः तस्य दक्षिणा अप्सरसस्तावा नाम सनायुधं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा प्रजापतिर्विश्वकर्मा मनो गन्धर्वः तस्य ऋक्सामान्यप्सरसयेष्टयो नाम सनायुधं ब्रह्मक्षत्रं पातु तस्मै स्वाहा वाक्ताभ्यः स्वाहा सनो भुवनस्य पते प्रजापते यस्य उपरे गृहायस्य वेदा अस्मै ब्रह्मणेऽस्मै क्षत्राय महेशर्माय च स्वाहा समुद्रो नभस्वनार्द्रदानशम्भो मायो भोरभिमावाय स्वाहा मारुतोऽसि मरुताङ्गणशब्दोर्मायो भोरभिमावाय स्वाहा अवस्योरासुदुमस्वाञ्छम्भोर्मायो भोरभिमावाय स्वाहा यास्ते अग्नेसौर्योर्चामादे तन्वन्ते रश्मिभिः ताभ्यः अद्य सर्वाभिरुचे जनाय नस्कृते रुचन्नो देह्य ब्राह्मणेषु रुचज्ञराजासु नस्कृते रुचं दिष्ट्येषु शूद्रेषु मये देह्य रुचारुचम् अत्वायामे ब्रह्माणामन्दमानस्तुदाशास्ते गजामानो अव्यक्ते हेलमानो वरुणेह बोद्धुरो सज्ञ समान आय प्रमोषि स्वर्णधर्म स्वाहा स्वर्णार्क स्वाहा स्वर्णशुक्र स्वाहा स्वर्णज्योति स्वाहा स्वर्णसूर्य स्वाहा अग्नेय
नज्ञसवासां कृतेन दिव्यज्ञसोपर्णं वयसा बृहन्तम् येन गमेमप्रध्नस्याविष्टपज्ञस्वरुहान अधिनागमुत्तमम् पक्षा अजरोपतत्र नो याभ्याभ्य रक्षाज्ञस्य बहज्ञस्यग्ने ताभ्यां पदेम सुकृतामुलोकं यत्र ऋषायो जग्मः प्रथमज पुराणाः किन्दुर्दक्षस्येन ऋता बाहिरण्यपक्षशकुनो भोरण्यो महान् सधस्थे ध्रुवानिषत्तो नमस्ते अस्तु मामाहिग्नसे शिवो मोर्धासे पृथिव्यानोर्जपामोषादीनां विश्वायुष्कर्मा सप्रधानमस्पथे विश्वस्य मूर्धन्नधे तिष्ठसे श्रुतस्य मुद्रेते हृदयमप्स्वायु तपोधत्तो दधिम्भिन्दा शिवस्पर्जन्यादन्तरिक्षात् पृथिव्यास्ततो नो प्रत्यावा इष्टो यज्ञो भृगोभिराशेर्दावसोभिः तस्य न इष्टस्य प्रेतस्य द्रवेणेहागमेः इष्टो अग्निराहोदप्यपर्तो न इष्टज्ञ हविः स्वकेदं देवेभ्यो नमः यदा कोदात् समसस्रोद्धृतो वा मनसो वा सम्भृत चक्षुषो वा तदा न प्रातः सुकृतामुलोकं यत्र ऋषायो जग्मः प्रथमज पुराणाः एतज्ञसाधस्थपरे ते दधामि यमावहाच्छवद् जातवेदाः अन्वागन्ता यज्ञपादर्वा अत्र तज्ञस्मा जानीत परमे व्योमन् एतञ्जानाथ परमे व्योमन् देवाः सदस्था विदरोपमस्याम् यदा गच्छात् पथभक्तवयाने रिष्टापूर्ते कृत्वता विरस्मै स्वाग्ने प्रदे जागृहित्वमिष्टापूर्ते सज्ञसृजधामयं च अस्मिन् सुधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सेदता येन वहसि सहस्रं येनाग्न सर्ववेदसम् येन मयि यज्ञन्नो न यस्मद्देवेषु गन्तवे यद्दत्तं यत्पारादानं यत्पूर्तं याश्च दक्षिणाः तदग्निर्वैश्वकर्मणस्मद्देवेषु नो दधत् यत्र धारा अनापेता मधो अद्भुतस्य जयाः तदग्निर्वैश्वकर्मणस्मद्देवेषु नो दधत् ये अग्नयः पाञ्चजन्या अस्यां पृथिव्यामधि येषामसि त्वमुत्तमः प्रणोपातवे सुमः पात्रहत्याय समासवृतनाशाख्याय च इन्द्रत्वा वर्तयामसे सहदानं पुरोः दक्षयन्तामहस्तमिं रसम्पेन कुणारुम् अभिवृत्रं वर्धमानं पेयारुमुपादामिन्द्रतवसा जगन्था विना इन्द्रमृधो जहिनी चायच्छ पृतन्यतः तो अस्माम् अभिदा सत्यधरङ्गमयातमाः मृगाणभीमकोचरो गिरिष्ठा पारावता जगन्धा परस्याः ऋगज्ञसज्ञसाय पविमिन्द्रदिग्मं विशत्रो अन्ताश्ले विमृधो नुदस्व वैश्वानरो न ऊतय प्रयातु परापताः अग्निर्न सुष्ठुतिरुप पृष्ठो दिव्यपृष्ठो अग्न्यः पृथिव्यां पृष्ठो विश्वावोषधीराविवेश वैश्वानरसहसा पृष्ठो अग्न्यस्तनोदिवासरिषस्पादुनक्तम् पश्यामतं कामामग्ने तवोति
अस्यामारयज्ञरायव स्ववेरम् अस्यामवाजमभिभाजयन्तोऽस्यामद्युम्नमजराजरन्ते वयन्ते अद्यरारिमाहि कामामुत्तानहस्तानमसोपसद्य यज्येष्ठेन मनसा यक्षिदेवानश्रेधतामन्माना विप्रो अग्ने धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु न शुभे संयविष्टदासुषोड्रग्रः पायिष्णुधि गिराः रक्षातोकमुदत्मना अतः माधवः पातु अस्मान् अग्निः देवः दुष्टरीतुः अदाभ्यः इदं क्षत्रं रक्षतु पातु अस्मान् रथन्तरमिति रथं तरं सामभिरिति सामाभिः पातु अस्मान् गायत्री छन्दसां विश्वरूपेति विश्वरूपा त्रिवृदिति त्रिवृत् नः विष्ठयेति विस्थया स्तोमः अह्नां समुद्रः वातः इदम् ओजः पिपर्तु उग्रा दिशाम् अभिभूतिरित्यभिभूतिः वयोधा इति वयः धाः शुचिः शुक्रे अहनि ओजसीना इन्द्र अधिपतिरित्यधिपतिः पिपृतात् अतः नः महि क्षत्रं विश्वतः धारय इदं बृहत् साम क्षत्रभृदिति क्षत्रभृत् वृद्धवृष्णियमिति वृद्धवृष्णियम् तृष्टुभा ओजः शुभितम् उग्रवीरमित्युग्रवीरम् इन्द्र स्तोमेन पञ्चदशेनेति पञ्चदशेन मध्यम् इदं वातेन सगरेण रक्षा प्राची दिशाम् सह यशा इति सह यशाः यशस्वती विश्वे देवाः प्रावृषा अह्नां सुवर्वतीति सुवहवती इदं क्षत्रं दुष्टरम् अस्तु ओजः अनाधृष्टमित्यनाधृष्टम् सहस्रियं सहस्वत् वैरूपे सामन् इह तत् शकेम जगत्या एनं विक्षु एति वेशयामः विश्वे देवाः सप्तदशेनेति सप्तदशेन वर्चः इदं क्षत्रं सलिलवातमिति सलिलवातम् उग्रं धर्त्री दिशां क्षत्रम् इदं दाधार उपस्थेत्युपस्था आशानां मित्रवदिति मित्रावत् अस्तु ओजः मित्रावरुणेति मित्रा आवरुण शरदा अह्नां चिकित्नु इति अस्मै राष्ट्राय मही शर्मा यच्छतं वैराजे सामन् अधीति मे मनीषा अनुष्टुभेत्यनुस्तुभा संभृतमिति संभृतं वीर्यं सहः इदं क्षत्रं मित्रवदिति मित्रावत् आर्द्रदान्वित्यार्द्रदानो मित्रावरुणेति मित्रा आवरुणा रक्षतम् आधिपत्यैरित्याधिपत्यैः सम्राडिति सम्राट् दिशां सहसाम्नीति सहसाम्नी सहस्वती ऋतुः हेमन्तः विष्ठयेति विस्थया नः पिपर्तु अवस्युवाता इत्यवस्युवाताः बृहतीः नु शक्वरीः इमं यज्ञम् अवन्तु नः घृताचीः सुवर्वतीति सुवहवती सुदुघेति सुदुघा नः पयस्वती दिशां देवी अवतु नः घृताची त्वं गोपाः पुर एतेति पुरः एता उत पश्चात् बृहस्पते याम्यां युङ्धि वाचम् ऊर्ध्वा दिशां रन्तिः आशा ओषधीनां संवत्सरेणेति संवत्सरेण सविता नः अह्नां रेवत् साम अतिच्छन्दा इत्यतिच्छन्दाः
उ छन्दः अजातशत्रुरित्यजात शत्रुः स्यो नः अस्तु स्तोमत्रयस्त्रिगंश इति स्तोमत्रयस्त्रिगंशे भुवनस्य पत्नी विवस्वद्वात इति विवस्वत् वाते अभीति नः गृणाहि घृतवतीति घृतवती सवितः आधिपत्यैरित्याधिपत्यैः पयस्वती रन्तिः आशा नः अस्तु ध्रुवा दिशां विष्णुपत्नीति विष्णुपत्नी अघोरा अस्य ईशाना सहसः या मनोता बृहस्पतिः मातरिश्वा उत वायुः सन्धुवाना इति संधुवानाः वाताः अभीति नः गृणन्तु विष्टम्भ इति विस्तम्भः दिवः धरुणः पृथिव्याः अस्य ईशानाः जगतः विष्णुपत्नीति विष्णुपत्नी अस्य ईशाना जगतः विष्णुपत्नीति विष्णुपत्नी विश्वव्यचा इति विश्वव्यचाः इषयन्ति सुभूतिरिति सुभूतिः शिवा नः अस्तु अदितिः उपस्थ इत्युपस्थे वैश्वानरः नः ऊत्या पृष्ठः दिवि अन्विति नः अद्य अनुमतिरित्यनुमतिः अन्विति अन्विति इत् अनुमत इत्यनुमते त्वं कया नः चित्रः एति भुवते कः अद्य युङ्क्ते ॐ नमः ते रुद्रा मन्यवे उतो इति ते इषवे नमः नमः ते अस्तु धन्वने बाहुभ्यामिति बाहुभ्याम् उत ते नमः या ते इषुः शिवतमेति शिवतमा शिवं बभूव ते धनुः शिवा शरव्या या तव तया नः रुद्रा मृडया या ते रुद्रा शिवा तनूः अघोरा अपापकाशिनीत्यपापकाशिनी तया नः तनुवा शन्तमयेति शन्तमया गिरिशन्तेति गिरिशन्त अभीति चाकशीः याम् इषुं गिरिशन्तेति गिरिशन्त हस्ते बिभर्षि अस्तवे शिवां गिरित्रेति गिरित्र तां कुरु मा हिगुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिश अच्छा वदामसि यथा नः सर्वम् इत जगत् अयक्ष्मं सुमना इति सोमना आह असत् अधीति अवोचत् अधिवक्तेत्यधिवक्ता प्रथमः दैव्यः भिषक अहीन् च सर्पान् जम्भयन् सर्वाः च यातु धान्य इति यातु धान्यः असौ यः ताम्रः अरुणः उत बभ्रुः सुमङ्गल इति सुमङ्गलः ये च इमां रुद्राः अभितः दिक्षु श्रिताः सहस्रश इति सहस्राशः अवेति एषाम् एडः हीमहे असौ यः अवसर्पतीत्यवसर्पति नीलग्रीव इति नीलग्रीवः विलोहित इति विलोहितः उत एनं गोपा इति गोपाः अदृशन् अदृशन् उदाहार्य इत्युदाहार्यः उत एनं विश्वा भूतानि सह दृष्टः मृडयाति नः नमः अस्तु नीलग्रीवायेति नीलग्रीवाय सहस्राक्षायेति सहस्र अक्षाय मीढुषे अथो इति ये अस्या सत्त्वानः अहं तेभ्यः अकरं नमः प्रेति मुञ्चा धन्वनः त्वम् उभयोः आर्त्नियोः ज्यां याः च ते हस्ते इषवः परेति ताः भगव इति भगवः वप अवतत्येत्यवातत्य धनुः त्वं सहस्राक्षेति सहस्र अक्ष शतेषुध इति शत इषुधे निशीर्येति निशीर्य शल्यानां मुखा शिवः नः सुमना इति सुमना आह भवात् विज्यमिति वीज्यं धनुः कपर्दिनः विशल्यः बाणवानिति बाणवान् उत अनेशन् अस्य इषवः आभुः अस्य
या निषङ्गतिः या ते एहेतिः मीढुष्टमेति मीढुः तमा हस्ते बभूव ते धनुः तया अस्मान् प्रतिदधानेभ्य इति प्रतिदधानेभ्यः चापः नमः नमः आयच्छद्भ्य इत्यायच्छद्भ्यः विसृजद्भ्य इति विसृजतेभ्यः चापः नमः नमः अस्यद्भ्य इत्यस्यद्भ्यः विद्यद्भ्य इति विद्यतेभ्यः चापः नमः नमः श्रेयो वसीय आयत्सम्भूतं चित्रकेतुस्प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्वानातपञ्जस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
नमः आसीनेभ्यः शयानेभ्यः चापः नमः नमः स्वपद्भ्य इति स्वपत्भ्यः जाग्रद्भ्य इति जाग्रत्भ्यः चापः नमः नमः तिष्ठद्भ्य इति तिष्ठत्भ्यः धावद्भ्य इति धावत्भ्यः चापः नमः नमः सभाभ्यः सभापतिभ्य इति सभापतिभ्यः चापः नमः नमः अश्वेभ्यः अश्वपतिभ्य इत्यश्वपतिभ्यः चापः नमः नमः आव्याधिनीभ्य इत्याव्याधिनीभ्यः विविध्यन्तेभ्य इति विविध्यन्तेभ्यः चापः नमः नमः उगणाभ्यः त्रिगंहतेभ्यः चापः नमः नमः गृत्सेभ्यः गृत्सपतिभ्य इति गृत्सपतिभ्यः चापः नमः नमः व्रातेभ्यः व्रातपतिभ्य इति व्रातपतिभ्यः चापः नमः नमः गणेभ्यः गणपतिभ्य इति गणपतिभ्यः चापः नमः नमः विरूपेभ्य इति विरूपेभ्यः विश्वरूपेभ्य इति विश्वरूपेभ्यः चापः नमः नमः महद्भ्य इति महत्भ्यः क्षुल्लकेभ्यः चापः नमः नमः रथिभ्य इति रथिभ्यः अरथेभ्यः चापः नमः नमः रथेभ्यः रथपतिभ्य इति रथपतिभ्यः चापः नमः नमः सेनाभ्यः सेनानिभ्य इति सेनानीभ्यः चापः नमः नमः क्षत्रुभ्य इति क्षत्रुभ्यः संग्रहीतृभ्य इति संग्रहीतृभ्यः चापः नमः नमः तक्षभ्य इति तक्षाभ्यः रथकारेभ्य इति रथकारेभ्यः चापः नमः नमः कुलालेभ्यः कर्मारेभ्यः चापः नमः नमः पुञ्जिष्टेभ्यः निषादेभ्यः चापः नमः नमः इषुकृभ्य इति शुकृतभ्यः धन्वकृभ्य इति धन्वकृतभ्यः चापः नमः नमः मृगयुभ्य इति मृगयुभ्यः श्वनिभ्य इति श्वनिभ्यः चापः नमः नमः श्वभ्य इति श्वभ्यः श्वपतिभ्य इति श्वपतिभ्यः चापः नमः नमः भवाय च रुद्राय च नमः सर्पाय च पशुपतय इति पशुपतये च नमः नीलग्रीवायेति नीलग्रीवाय च शितिकण्ठायेति शितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशायेति व्युक्तकेशाय च नमः सहस्राक्षायेति सहस्राक्षाय च शतधन्वन इति शतधन्वने च यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः
अस्यामेव प्रतिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा।